जय श्री कुल देवता। संकष्टी चतुर्थी पर गणेश हृदय स्तोत्र का श्रद्धा से पाठ करें। यह दिव्य स्तोत्र के 11 पाठ विघ्न, संकट, धन व्यापार की बाधा और मनोकामना पूर्ति हेतु अत्यंत प्रभावशाली माने गए हैं। तो आइए प्रारंभ करते हैं इस दिव्य स्तोत्र पाठ को। श्री गणेश हृदय स्तोत्रम्। श्री गणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं
लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं
हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्म विष्णु शिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्म विष्णु शिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकं सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्म विष्णु शिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं
श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम्। एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम्। पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकम्। सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम्। मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे। वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं। सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृत्पद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं। दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकम्। यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम्। एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम्। पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकम्। सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम्। मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे। वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं। सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृत्पद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं। दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकम्। यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः। श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम्। एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम्। पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं
वन्दे हृद्गणनायकम् सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः श्रीगणेशाय नमस्तुभ्यं विघ्नराजाय धीमहि हृदिस्थं सर्वदेवानां वन्दे सिद्धिविनायकम् एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हृदि नित्यं भजाम्यहम् पाशाङ्कुशधरं देवं मोदकप्रियमीश्वरं भक्ताभीष्टप्रदातारं वन्दे हृद्गणनायकम् सिन्दूरवर्णं सुरश्रेष्ठं नागयज्ञोपवीतिनम् उमासुतं जगन्नाथं हृदयेशं नमाम्यहम् मूषकवाहनमारूढं सर्वलोकैकपूजितं करुणासागरं देवं हृदि गणपतिं भजे वेदवेदाङ्गवेद्यं तं ब्रह्मविष्णुशिवात्मकं ज्ञानदं बुद्धिदं शान्तं हृदये गणनायकं सर्वसिद्धिप्रदं देवं सर्वकार्यप्रसाधकं हृदपद्मे संस्थितं नित्यं वन्दे विघ्नविनाशकं दारिद्र्यदुःखशमनं मङ्गलं मङ्गलप्रदं हृदयस्तोत्रपाठेन तुष्येद्देवो विनायकं यः पठेत् शृणुयान्नित्यं श्रद्धाभक्तिसमन्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशहृदयप्रसादतः श्रीगणेशहृदयस्तोत्रम् श्रीगणेशार्पणमस्तु।